लिंगपुराणान्तर्गत श्री शिवहृदयम् अस्य श्री शिवहृदयस्तोत्र महामन्त्रस्य वामदेव ऋषिः पंक्तैश्छन्दः श्री सांब सदाशिवदेवताः ओं बीजं नमः शक्तिः शिवायेति कीलकम् मम चतुर्वर्गफलाप्तये श्री सांब सदाशिवहृदय मंत्र जपे विनियोगः ध्यानम् वामाङ्गण्यस्तवामेतरकरकमलायास्तथा वामहस्त न्यस्ता रक्तोत्पलाया स्तनपरिविलसत् वामहस्तप्रियायाः सर्वाकल्पाभिरामो धृतपरशुमृगाभीष्टदः काञ्चनाभः ध्येयः पद्मासनस्थः स्मरललितवपुः सम्पदे पार्वतीशः ॐ प्रणवो मे शिरः पातु मायाबीजं शिखां मम प्रासादो हृदयं पातु नमो नाभिं सदावतु लिंगं मे शिवः पायात् अष्टार्णं सर्वसन्धिषु ध्रुवः पादयुगं पातु कटिं माया सदावतु नमः शिवाय कण्ठं मे शिरो माया सदावतु शक्त्यार्णः सदा पायात् आपादतलमस्तकं सर्वदिक्षु च वर्णव्याकृत्पद्मार्णः पापनाशनगा वाग्बीजपूर्वः पञ्चार्णो वाचां सिद्धिं प्रयच्छतु लक्ष्मीं दिशतु लक्ष्यार्थः कामाद्यः काममिच्छतु परापूर्वस्तु पञ्चार्णः परलोकं प्रयच्छतु मोक्षं दिशतु दाराद्यः केवलं सर्वदावतु त्र्यक्षरी सहितः शम्भुगो त्रिदिवं सम्प्रयच्छतु सौभाग्या विद्या सहितः सौभाग्यं मे प्रयच्छतु षोडशी सम्पुटतः शम्भुः सर्वदा मां प्ररक्षतु एवं द्वादश भेदानि विद्यायाः सर्वदावतु सर्वमन्त्रस्वरूपश्च शिवः पायान्निरन्तरम् यन्त्ररूपः शिवः पातु सर्वकालं महेश्वरः शिवस्य पीठं मां पातु गुरुपीठस्य दक्षिणे वामे गणपतिः पातु श्रीदुर्गा पुरतोऽवतु क्षेत्रपालः पश्चिमे तु सदा पातु सरस्वती आधारशक्तिः कालाग्निरुद्रो माण्डूकसंहितः आदिकूर्मावरागश्च अनन्तः पृथिवी तथा एतान् मां पातु पीठादः स्थिताः सर्वत्र देवताः मगार्णवे जलमये मां पायादमृतार्णवः रत्नद्वीपे च मां पातु सप्तद्वीपेश्वरस्तथा तथा हेमगिरिः पातु गिरिकारणभूमिषु मां पातु नन्दनोद्यानं वापिकोद्यानभूमिषु कल्पवृक्षः सदा पातु मम कल्पसकेतुषु भूमौ मां पातु सर्वत्र सर्वदा मणिभूतलं गृहं मे पातु देवस्य रत्ननिर्मितमण्टपम् आसने शयने चैव रत्नसिंहासनं तथा धर्मज्ञानं च वैराग्यमैश्वर्यं चानुगच्छतु अथ ज्ञानमवैराग्यमनैश्वर्यं च नश्यतु सत्त्वरजस्तमश्चैव गुणान् रक्षन्तु सर्वदा मूलं विद्या तथा कन्दुनालं पद्मं च रक्षतु पत्राणि मां सदा पातु केसराकर्णिकावतु मण्डलेषु च मां पातु सोमसूर्याग्निमण्डलम् आत्मात्मानं सदा पातु अन्तरात्मानरात्मनो पातु मां परमात्मापि ज्ञानात्मा परिरक्षतु वामा ज्येष्ठा तथा श्रेष्ठा रौद्री काली तथैव च कलपूर्वा विकर्णी बलपूर्वा तथैव च बलप्रमथनी चापि सर्वभूतदमन्यत मनोन्मनी च नवमी एता मां पातु देवताः योगपीठः सदा पातु शिवस्य परमस्य मे श्रीशिवो मस्तकं पातु ब्रह्मरन्ध्रमुमावतु हृदयं हृदयं पातु शिरः पातु शिरो मम शिखां शिखा सदा पातु कवचं
ललाटं पातु हृल्लेख गगनं नासिकावतु राकागण्डयुगं पातु ओष्ठौ पातु करालिकः जिह्वां पातु मगेश्वासो गायत्री मुखमण्डलं ताळुमूलं तु सावित्री जिह्वामूलं सरस्वती वृषध्वजः पातु कण्ठं क्षेत्रपालो भुजौ मम चण्डीश्वरः पातु वक्षो दुर्गा कुक्षिं सदावतु स्कन्दो नाभिं सदा पातु नन्दी पातु कटिद्वयं पार्श्वौ विघ्नेश्वरः पातु पातु सेनापतिर्बलिं ब्राह्मी लिङ्गं सदा पाय असितानादिभैरवाग उरुभैरवयुक्ता च गुदम्पायान्मगेश्वरगा चण्डयुक्ता च कौमारि चोरुयुग्मं च रक्षतु वैष्णवी क्रोधसंयुक्ता जानुयुग्मं सदावतु उन्मत्तयुक्ता वारागि जङ्घयुग्मं प्ररक्षतु कपालयुक्ता मागेन्द्रिगुल्पौ मे परिरक्षतु चामुण्डा भीषणयुता पादपृष्ठे सदावतु संगारेण युता लक्ष्मीरक्षेत् पादतले उभे पृथगट्टौ मातरस्तु नखान् रक्षन्तु सर्वदा रक्षन्तु रोमकूपाणि असिताङ्गादिभैरवाग वज्रहस्तश्च मां पायात् इन्द्रः पूर्वे च सर्वदा आग्नेयां दिशि मां पातु शक्तिहस्तो न लोमगान् दण्डहस्तो यमः पातु दक्षिणादिशि सर्वदा निर्हृतिः खड्गहस्तैश्च नैऋत्यां दिशि रक्षतु प्रतीच्यां वरुणः पातु पाशहस्तश्च मां सदा वायव्यां दिशि मां पातु रजहस्तः सदा गतिः उदीच्यां तु कुबेरस्तु गदा हस्तप्रतापवान् शूलपाणिः शिवः पायादीशान्यां दिशि मां सदा कमण्डुलधरो ब्रह्मा ऊर्ध्वं मां परिरक्षतु अधस्तात् विष्णुरव्यक्तश्चक्रपाणिः सदावतु ॐ ग्रौं ईशानो मे शिरः पायात् ॐ ह्रैं मुखं तत्पुरुषोऽवतु ॐ ग्रूं अघोरो हृदयं पातु ॐ ग्रीं वामदेवस्तु गुह्यकम् ॐ ग्रां सद्यो जातस्तु मे पादौ ॐ ह्रां ग्रीं ग्रूं ग्रैं ग्रौं ग्रः पातु मे शिखाम् अनुक्तमपि यत्स्थानं तत्सर्वं शङ्करोऽवतु इति मे कथितं नन्दिन् शिवस्य कृतयं परं मन्त्रयन्त्रस्तदेवानां रक्षणात्मकमद्भुतं सहस्रावर्तनात् सिद्धिं प्राप्नुयान् मन्त्रवित्तमः शिवस्य कृतयेनैव नित्यं सप्ताभिमन्त्रितं तोयं पीत्वेप्सितां सिद्धिं मण्डलान् लभते नरः वन्द्या पुत्रवती भूयात् रोगी रोगात् विमुच्यते चन्द्रसूर्यग्रगे नद्यां नाभिमात्रोदके स्थितः मोक्षान्तं व्रजभेत् भक्त्या सर्वसिद्धीश्वरो भवेत् रुद्रसंख्या जपात् रोगी निरोगी जायते क्षणात् उपोषितप्रदोषे च श्रावण्यां सोमवासरे शिवं सम्पूज्य यत्नेन हृदयं तत्परो जपेत् कृत्रिमेषु च रोगेषु वातपित्तज्वरेषु च त्रिसप्तमन्त्रितं तोयं पीत्वारोग्यमवाप्नुयात् नित्यमष्टोत्तरशतं शिवस्य कृतयं जपेत् मण्डलान् लभते नन्दिन् सिद्धिदं नात्र संशयः किं बहुक्तेन नन्दीश शिवस्य कृतयस्य च जपित्वा तु मगेशस्य वागणत्वमवाप्स्यसि इति श्रीलिङ्गपुराणे उत्तरभागे वामदेवनन्दीश्वर संवादे शिवहृदयस्तोत्रनिरूपणं नाम 68तमोऽध्यायः सम्पूर्णम्।